स्तस्य वित्ताद अस्मभ्यं क्षत्रमजरगं सुवीर्यं गोमदश्ववदुपसन्नु देह भगोह दाता भगयित् प्रदाता भगो देवी फल्गुनीराविवेश भगस्येत्तं प्रसवंगमेम यत्र देवैः सधमादं मदेम आयातु देवस्य वितोपयातु हिरण्ययेन सुवृतारथेन वहनहस्तगं सुभगं विद्मनापसं प्रयच्छन्तं पपुरीं पुण्यमच्छ हस्तः प्रयच्छत्तमृतं वसीयः दक्षिणेन प्रतिगृह्णीम एनत् दातारमद्य सविता विधेय यो नो हस्ताय प्रसुवाति यज्ञं शतमानो भवति शतक्षरः शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति आयुर्वै हिरण्यम् आयुष्या एवैनमभ्यतिक्षरन्ति तेजो वै हिरण्यम् तेजस्या एवैनमभ्यतिक्षरन्ति वर्षो वै हिरण्यम् वर्चस्या एवैनमभ्यतिक्षरन्ति